श्रीमद् वाल्मीकि रामायणं अयोध्याकाण्डं षोडशः सर्गः सुमन्त्रो रामसमीपमेत्य तं प्रति तदानयन विषयं दशरथनियोगं न्यवेदयन् निर्गतश्च रामः कनकमयं रथमारुह्य छत्रचामरधारिणा लक्ष्मणेन वीज्यमानः करितुरघदलैः परिवार्यमानाश्चानन्दो धुरनर नारीभिर् गीयमानं स्वयशः शृण्वन्नेव दशरथं द्रष्टुं निर्ययौ सत्तदन्तःपुरद्वारं समतीत्य जनाकुलं प्रविविक्तां ततः कक्ष्यामाससादपुराण पुराणवीत् प्रासकार्मुक बिभ्रन् बिभ्रद्भिर्युवाभिर्मृष्टकुण्डलैः अप्रमादिभिरैकाग्रैः स्वनुरक्तोरधिष्ठिताम् अत्र काषायिनो वृद्धान् वेत्रपाणीन् स्वलङ्कृतान् ददश विष्टितान् द्वारि अस्यध्यक्षान् सुसमाहितान् ते समीक्ष्य समायान्तं रामप्रियचिकीषवः सहसोत्पतिताः सर्वे ह्यासनेभ्यः स सम्भ्रमाः तानुवाच विनीतात्मा सूतपुत्रप्रदक्षिणः क्षिप्रमाख्यात रामाय सुमन्त्रो द्वारि तिष्ठति ते राममुपसङ्गम्य भर्तुप्रियविच्छिकीषवः सहभार्याच्च रामाय समभार्याय रामाय क्षिप्रमेवाच चक्षिरे प्रतिवेदितमाज्ञाय सूतमभ्यन्तरं पितुः तत्रैवानाययामास राघवप्रियकाम्यया तं वै श्रवण सङ्काशम् उपविष्टं स्वलङ्कृतं ददर्श सूतपर्यङ्के सौवर्णे सोतरच्छदे वराहरुधिराभेण शुचिना च सुगन्धिना अनुलिप्तं परार्ध्येन चन्दनेन परन्तपं स्थितया पार्श्वतश्चापि वालव्यजनहस्तया उपेतं सीतया भूयश्चित्रया शशिनं यथा तं तपन्तमिवाधि उपपन्नं स्वचेजसा ववन्दे वरदं वन्दी विनयज्ञो विनीतवत् प्राञ्जलि सुसुखं दृष्ट्वा विहारशयनासने राजपुत्रमुवाचेदं सुमन्त्रो राजसत्कृतः कौसल्या सुप्रजा राम पितां त्वां द्रष्टुमिच्छति महिष्यापि हि कैकेया गम्यतां तत्र माचिरम् एवमुक्तस्तु संहृष्टो नरसिंहो महाद्युतिः ततः सम्मानयामास सीतामिदमुवाचः देवी देवश्च देवी च समागम्य मदन्तरे मन्त्रये ते ध्रुवं किञ्चित् अभिषेचन संहितं लक्षयित्वा ह्यभिप्रायं प्रियकामासु दक्षिणा संचोदयति राजानं मदर्थमसि ते क्षणा सा प्रहृष्टा महाराजं हितकामानुवर्तिनी जननी चार्थकामा मे केकयाधिपतेः सुता दिष्ट्या खलु महाराजो महिष्या प्रियया सह सुमन्त्रं प्राहिणो दूतमर्थकामकरं मम यादृशी परिषत् तत्र तादृशो धूत आगतः ध्रुवमद्यैव मां राजा यौवराज्येऽभिषेक्ष्यति हन्त शीघ्रमितो गत्वा द्रक्ष्यामि च महीपतिं सह त्वं परिवारेण
सुखमास्वरमस्वच्छ पतिसम्मानिता सीता भर्तारमसिते क्षणा आध्वारमनुव्रवव्राज मङ्गलान्यभिदद्युषी राज्यं द्विजातिभिर्जुष्टं राजसूयाभिषेचनं कर्तुमर्हति ते राजा वासवस्येव लोककृत् दीक्षितं व्रतसम्पन्नं वराजिनधरं शुचिं कुरङ्गशृङ्गपाणिं च पश्यन्ति त्वां भजाम्यहम् पूर्वां दिशं वज्रधरो दक्षिणां पातु ते यमः वरुणः पश्चिमामाशां धनेशस्तूत्तरां दिशम् अत सीतामनुज्ञाप्य कृतकौतुकमङ्गलः निश्चक्राम सुमन्त्रेण सह रामो निवेशतनात् पर्वतादिव निष्क्रम्य सिंहो गिरिगुहाशयः लक्ष्मणं द्वारि सोपश्यत् प्रह्वाञ्जलिपुटं स्थितम् अत मध्यमकक्ष्यायां समागच्छत् सुहृज्जनैः स सर्वानर्तिनो दृष्ट्वा समेत्य प्रतिनन्द्य च ततः पावकसङ्काशं मारुरोह रथोत्तमं वैयाघ्रं पुरुषव्याघ्रो राजितं राजनन्दनः मेघनादमसंभादं मणिहेम विभूषितं मुष्णन्तमिव चक्षूंषि प्रभया मेरुवर्चसं करुणे शिशुकल्पैश्च युक्तं परमवाजिभिः हरियुक्तं सहस्राक्षो यतमिन्द्र इवाशुघम् प्रययौ तूर्णमास्थाय राघवो ज्वलितश्रिया सपर्जन्य इवाकाशे स्वनवानभिनादयन् निकेतान्निर्ययौ श्रीमान् महाभ्रादिव चन्द्रमाः चित्रवाचामरपाणिस्तु लक्ष्मणो राघवानुजः जुगोपभ्रातरं भ्रात्रा रथमास्थाय पृष्ठतः ततो हलहलशब्दस्तुमुलः समजायत तस्य निष्क्रममानस्य जनौघस्य समन्ततः ततो ह्य हयवरा मुख्या नागाश्च गिरिसन्निभाः अनुजग्मुस्तता रामं शतशोतसहस्रशः अग्रतश्चास्य सन्नद्धाश्चन्दन गुरुभूषिताः खड्गचापधरा शूरा जग्मुराशा शंसवो जनाः ततो वादित्रशं त्रशब्दाश्च स्तुतिशब्दाश्च बन्दिनां सिंहनादाश्च शूराणां ततः शुश्रुविरेफति हर्म्यवातायनस्थाभिर्भूषिताभिः समन्ततः कीयमानः सुपुष्पैर् गैर्ययौ स्त्रीभिररिन्दमः रामं सर्वानवाद्याङ्गो रामपि प्रीषया ततः तथेभिरज्ञैर्हर्म्यैस्ताः क्षितिस्ताश्च ववन्दिरे नूनं नन्दति ते माता कौसल्या मातृनन्दन पश्यन्ति सिद्धयात्रं त्वां पित्र्यं राज्यमुपस्थितं सर्वसीमन्तिनीभ्यश्च सीता सीमन्तिनीवरा अमन्यन्त हि माता नार्यो रामस्य हृदयप्रियां तया सुचरितं देव्या पुरा नूनं महत्त्वम्
तपः रोहिणी वशशाङ्केन रामसंयोगमापया इति प्रासादशृङ्गेषु प्रमदाभिर्नरोत्तमः शुश्रावराजमार्गस्थः प्रिया वाच उदाहृताः स राघवस्तत्र तदा प्रलापन् शुश्रावलोकस्य समागतस्य आत्माधिकारा विविधाश वाच प्रहृष्टरूपस्य पुरे जनस्य एष श्रियं गच्छति राघवोऽद्य राजप्रसादात् विपुलां गमिष्यन् एते वयं सर्वसमृद्धकामा एषामयं नो भविता प्रशास्ता लाभो जनस्यास्य यदेष सर्वं प्रपत्स्यते राष्ट्रमिदं चिराय न ह्यप्रियं किञ्चन जातु कश्चित् पश्येन दुःखं मनुजाधिपेऽस्मिन् घोषवद्भिश्च हयैः सनागैः पुरःसरैः स्वस्तिकत्सूत मागतैः महीयमानः प्रवरैश्च वादिकैरभिषुष् अभिष्टुतो वैश्रवणो यथाययो करेणुमातङ्गरथाश्वसङ्कुलं महाजनौघैः परिपूर्णचत्वरम् प्रभूतरत्नं बहुपण्यसञ्चयं ददर्श रामो विमलं महापथम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे षोडशः सर्गः।